श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तदा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषिदन्तामिदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् आनार्याजुष्टमास्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैम्यम् अस्मगमाः पार्थ नैतद्वायु प्रपद्यते क्षुद्रं हृदय दौर्बल्यम् त्यक्तोत्तिष्ठ परं तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरुणा हत्वा हि महानुभावान् श्रेयो भोक्तं भोक्ष्ये महीहलोके। हत्वार्धा कामांस्तु गुरुनिहैव भुञ्जीया भोगान् रुधिरप्रदिग्धधान्। न चैताद्विद्मः कतरन्नो गर्यः यद्वा जयेम यादिवानो जयेयुः। यानेवा हत्वा नाजिजीविषामः ते स्थिताः प्रमुखे धाता राष्ट्रः। कार्पण्या दोषोपहत स्वभावः पृच्छामि त्वां धर्मसम्मूढचेतः। यच्चेयास्यान् निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं। साधिमां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुज्यत्। यच्चोकमृच्चोषणमिन्द्रियाणाम् आवाप्य भूमा वसपत्नवृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं पुलकेशः परं तपः न योत्स्या इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयो उभयोर्मध्ये विशिरन्तामिदं वचः। श्रीभगवानुवाच असोच्यानव्यसोचत्वं प्रज्ञावादांश च भाषसे। गतासु नागतासूंच नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वं नेमे जानादीपाः। न चैवा न भविष्यामः सर्वे वयामतः परम्। देहिनोऽस्मिन् यदा देहे कौमारं यौवनं जरा तदा देहान्तरप्राप्तिः धीरशस्त्र मुह्यति। मात्रा स्पर्शासु कौन्तेय शीतोष्णसुखदुःखदाः आगामापायिनो नित्याः तां स्थितिक्षस्व भारत। यं हीनाव्यदयं त्रेत्रे पुरुषं पुरुषशर्भा समदुःखा सुखं धीरं सोमृतात्वाया कल्पते। न सतो विद्यते भावः न भावो विद्यते सतः उभयोरपि दृष्ट्वान्तः त्वनयो सत्त्वादस्यभिः। अविनाशी तु तद्विद्धि येन सर्वमिदं तत्तं विनाशमव्यया सस्याना कच्चित् कर्तुमर्हति। अन्तवन्ता इमे देहः नित्यासोक्तो शरीरिणः अनासीनो प्रमेयस्य तस्मात् बुद्ध्वा स्वा भारत। या एनं वेत्ति हन्तारं याश्चैनं मन्यते हतम् उभ्यौ तौ न विजानीतः। न्यायं हन्ति न हन्यते न जायते म्रियते वा कदाचित्। न्यायं भूत्वा भविता वा न भूयः। अजो नित्या शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे। वेदविनाशीनं नित्यं यायेनामजामव्ययम्। कथं स पुरुषः पार्थ तं घातयति हन्तिकम्। वासांसि जीर्णानि यदा विहाय नवानि गृह्णाति नरोपराणि। तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः। न चैनं क्लेदयन्त्यापः न शोषयति मारुतः।
अचेद्यो यमादाह्यो यम् अक्लेद्यो सोष्या एव च नित्या सर्वगताः स्थाणुः अचलोऽयं सनातनः अव्यक्ताया मां चिन्त्यो यम् अविकार्यो यमुच्यते तस्मादेवं विदित्वेनं नानुशोचितुमर्हसि अदा चैवं नित्या जातं नित्यं वा मन्यसे मृतं तदापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मात् परिहार्येतेन न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्ता मध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यावत् पश्यति कच्चिद्धेनम् आश्चर्यावद्वद्वद्वदै तदैव चान्यः आश्चर्यावश्येमन्यः शृणोति श्रुत्वापेनं वेद न चैव कच्चित् देहि नित्यामवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मामपि चावेक्षेण विकम्पितुमर्हसि धर्मार्थी युद्धाच्चेयोऽन्यत् क्षत्रियस्य न विद्यते यादृच्छाया चोपापन्नं स्वर्गाद्वारा मापावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृश्यम् अथा चैवं इमं धर्मं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमावाप्स्यसि अकीर्तिं चापि भूतानि कदायिष्यन्ति ते व्ययम् सम्भावितस्या च कीर्तिः मरणादतिरिच्यते भयद्राणातु परतं मन्यन्ते त्वां महारथाः येषां च त्वां बहुमातः भूत्वा यस्यासि लाघवाम् आवास्यावाधां च बहुन् वदिष्यन्ति तव हिताः निदन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुद्दिष्ट कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमावाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे द्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्त्रि प्रत्यावायो न विद्यते स्वल्पमपस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखाह्यनन्ताश्च बुद्धायो व्यवसायिनां यामिमां पुष्पितां वाचां प्रपद्या विपश्चिताः वेदवाधारताः पार्थ नन्यथास्थितिवादिनः कामात्मानः स्वर्गापराः जन्मकर्माफलाप्रदं क्रियाविशेषबाहुलां भोगैश्वर्यागतिं प्रति भोगैश्वर्याप्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधानौ विधीयते त्रैगुण्या विषया वेदः निस्त्रैगुण्यो भवार्जुन विद्वान्तो नित्यासक्तास्तो निर्योगाक्षेम आत्मवान् यावानार्था उदापाने सर्वथा सम्प्लुतोदके तवान् सर्वेषु वेदेषु ब्रह्मण्यस्याभिजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्माफलहेतुर्भूः मा ते सङ्गोऽस्त्वा कर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्या सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण ह्यावारं कर्म बुद्धियोगात् धनञ्जय बुद्धो शरणमन्विच्छ कृपाणः फलहेतवः बुद्धियुक्तो जहातीह उभे सुकृता दुष्कृते
तस्माद्योगाय युज्यस्व योगाः कर्मासु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धा विनिर्मुक्ताः पदं गच्छन्त्यनानामयम् यादते मोहकलिकं बुद्धिर्यतितरिष्यति तदा गतांसि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रातिपन्ना ते यदा तस्याति निश्चला समाधावाचला बुद्धिः तदा योगामावाप्यसि। अर्जुन उवाच सितप्रज्ञस्य का भाषा समाधितस्य केशव सितदीहा किं प्रबाहेत किमसीता व्रजेत किम्। श्रीभगवानुवाच प्रजाहोति यथा कामान् सर्वान् पार्था मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञश्च धोष्यते दुःखेषु धनुद्विग्मनः सुखेषु विगतस्पृहः वीतरागाभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानपि स्नेहाः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहारते छायां कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिताः विषया विनिवर्तन्ते निराहारस्य देहिनः रसवज्जं रसोपस्य परं दृष्ट्वा निवर्तते एततोऽपि कौन्तेय पुरुषस्य विपश्चिताः इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयाम्य युक्त आसीत मत्परः वशेषि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता जायतो विषयान् पुंसः सङ्गस्तेषूपजायते सङ्गः सञ्जायते कामः कामक्रोधोद्विजायते क्रोधोद्भवति सम्मोहः सम्मोहः स्मृतिविभ्रमणः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेषायुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मावस्यैर्विधेयात्मा प्रसादामधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्ना चेतसो ह्यासु बुद्धिः पर्यावतिष्ठिते नास्ति बुद्धिरायुक्तस्य न चायुक्तस्य भावना न च भावायतः शान्तिः अशान्तस्य कुतो सुखम् इन्द्रियाणां हि चरतं यन्मनोनु विधीयते तदस्य हारति प्रज्ञां वायुर्नवमी मीमांभसा तस्मादस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियापेजः तस्य प्रज्ञा प्रतिष्ठिताः यानि सा सर्वभूतानां तस्यां जाग्राति संयामि यस्यां जाग्राति भूतानि सा निशा पश्यतो मुनेः अपूर्वमानमचल प्रतिष्ठं समुद्रामापाः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामाकामी विहाय कामान् यः सर्वान् पुमां चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्रह्मी स्थिताः पार्थ नैनं प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यते। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयदशोऽध्यायः समाप्तः। ॐ शान्ति शान्ति शान्तिः।